तदंगपाणि रक्षोपेति नेत्रम् त्रिसामरसामगस्सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुसुदर्शनकालेति दिग्बन्धः श्री विश्वरूप इति ध्यानम् श्री महाविष्णु प्रीत्यर्थे सहस्रनाम स्तोत्रपारायणे विनियोगः ध्यानम् श्रीयोधन्मत्प्रदेशे श्रीमणिविरसत्सैकते मौक्तिकानाम् माला गुप्ता सरस्तस्फटिकमणिनिभै मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरगभ्रैरुपरिविरचितै तृप्तपीयूषवश्यैः आनन्दीन पुनीयाधरिनलिनगगाशङ्कपाणिर्मुकुन्दः गोपादौ यस्य नाभिर्यतसुरनिलञ्चन्द्रसूर्योऽनेत्रे कर्णावाचा शिरोजो मुखमपि दहनो यस्य वासेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरगो गोगिगन्धर्वनेत्रे चित्रं रम्यतेदं त्रिभुवनवंशं विष्णुमीशं नमामि।